ఏ ప్రోగ్రామ్ మొదలుపెట్టినా భగవంతుడిని తలుచుకుని మొదలు పెడతాం. సో ఆ ట్రెడిషన్ మనం ఫాలో అవుతున్నాం, ఇంకా ఫాలో అవుతున్నాం. ఆ సాంప్రదాయం ఓకే ఇంకా गणनात्वा गणपतिगं हवामहे कविं कवीनामुपमस्य वस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसाधनम् ॐ महागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु। ॐ सरस्वत्यै नमः। ॐ गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः सनः परिषदति दुर्गाणि विश्वानावेव सिन्धुं दुरिताद्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् भस्मीभृति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान पृथ्वी भवतो आयतनयाय सेयो विश्वादिनो दुर्गः जातवेद सिन्धुर्ननावादुर्जाति परिषि अग्ने अत्रिमन्मनसा गृणानो अस्माकं वोच्यविता तनूनां वदनाजितकं सहमानमुग्नमग्निगुं हुवेम परम सधस्तात् सरपरिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरिताद्यग्निः प्रत्नोषिकमीठो अध्वरेषु सनाच होता नव्यश्च सत्सि स्वांशाग्ने तरुं विप्रयस्वाक्षभ्यं च सौभगमाय च स्व गोभिच्चुष्टमयिजो निषिक्तं तवेन्द्र विष्णोरनुसञ्चरेम नाकश्च पृष्ठमभिसंवसानो वैष्णवी लोकैः मा